स्थावरः स्थाणुः प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विन्वस्त विष्णु भूत धर्म योगो मका महामकः नक्षत्रणे में नक्षत्रीक्ष महाक्षामः समीहनः यज्ञो महेश्च क्रतुः सत्रं सतांगति सर्वदर्शी विमुक्तात्मा सर्वज्ञो शामुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुव्रत मनोहर जतः क्रोधो येन बाहुर्विदारणः स्वापनः स्वयशो व्याप्ति नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो जनेश्वरः कर्मकुरु धर्मी सर्वक्षरमक्षरम् अभिज्ञातशास्त्रं सुविदाता कृतलक्षणः गतिस्थितिविजयसहस्रः सिंहो भूतामहेश्वरः आदिदेवो महादेवो देवेशो देवगुरुः कृष्ण कृष्ण हरे हरे आकेकरस्थितपकननीक पद्मनेत्रं भूत्ये भवेन्नम भुजङ्गशयाङ्गनायाः माधुसमस्तगतां महनीयमूर्तिः भद्राणि मे दशतु भार्गवनन्दनायाः कामप्रदा भगवतोऽति कटाक्षमाला कल्याणमावहतु मे कमलालयायाः मया पते ततः मन्दरमीक्षणार्थं मदालसं च मकरालय कन्यकायाः दुष्कर्म कर्मपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः दृष्टिप्रहरुष्ट कमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्टमपुष्करविष्टरायाः
चेतनायै पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै